जम्भारातीभकुम्भोद्भवमिव ददतः सान्द्रसिन्धूररेणुं रक्तासिक्ता इवोघैः उदयगिरितटी धातुधाराद्रवस्य आयान्त्यातुल्यकालं कमलवनरुचे वारुणावो विभूत्यै भूयासुर्भासयन्तो भुवनमभिनवा भानवो भानवीयाः भक्तिप्रह्वाय दातुं मुकुलपुटकुटीकोटरक्रोडलीनां लक्ष्मीमाकृष्टुकामा इव कमलवनोद्घाटनं कुर्वते ये कालाकारान्धकारानन पतितजगत्साध्वसध्वंसकल्याः कल्याणं वः क्रियासुः किसलरुचयस्ते करा भास्करस्य गर्भेष्वम्भूरुहाणां शिखरिषु च सिताग्रेषु तुल्यं पतन्तः प्रारम्भे वासरस्य व्युपरति समये चैकरूपास्तथैव निष्पर्यायां प्रवृत्तास्त्रिभुवनभवनप्राङ्गणे पान्तु युष्मान् उष्माणं सन्तताध्वश्रमजमिव भृशं बिभ्रतो भ्रद्नपादाः प्रवृश्यत्युत्तरय्यत्विषि समुद्वीक्ष्य वीतावृतीन् प्राक् जन्तुस्तन्तून्यथायानतनु वितनुते तिग्मरोचिर्मरीचीन् ते सान्ध्रीभूयः सद्यः क्रमविशद दशासा दशाळी विशालम् शश्वत्सम्पादयन्तोऽम्बरममलमलं मङ्गलं वो दिशन्तु न्यक्कुर्वन्नोषधीशे मुषितरुचिशुचे वौषधिः प्रोषिता भास्वद्ग्रावोद्गतेन प्रथममिव कृताद्युद्गतिः पावकेन पक्षच्छेदव्रणासृत्कृत इव दृशदो दर्शयन् प्रातरद्रेः आताम्रस्तीव्रभानोः अनभिमतनुदेस्ताद्गभस्त्युद्गमो वः शीर्णघ्राणाङ्घ्रिपाणिर्व्रणपिरपघनैर्घर्घराव्यक्तघोषान् दीर्घाघ्रातानघौघैः पुनरपि घटयत्येक उल्लाघयन्यः घर्मांसोस्तस्य वोऽन्तर्द्विगुणघनघृणा निघ्ननिर्विघ्नवृत्तेः दत्तार्घाः सिद्धसङ्घैर्विदधतु गृणयः शीघ्रमम्हो विधातम् बिभ्राणा वामनत्वं प्रथममद तदैवांशवः प्रांशवो वः क्रान्ताकाशान्तराळास्तदनु दश दिशः पूरयन्तस्ततोऽपि द्वान्तादाचिद्यदेवद्विष इव बलिनो विश्वमाश्वश्नुमानाः कृच्छ्राणुच्चिराय हेलोपहसितहरयो हारिदश्वाहरन्तु उद्गाडेनारुनिम्ना विदधति बहुलं येरुणस्यारुणत्वम् मूर्धौ धूतौ खलीनक्षतरुधिररुचो ये रथाश्वाननेषु शैलानां शेखरत्वं श्रितशिखरिशिखास्तन्वते ये दिशन्तु प्रेङ्कन्तः के करांशोः खचितदिनमुखास्ते मयूखाः सुखं वः दत्तानन्दाः प्रजानां समुचितसमयाकृष्टसृष्टैः पयोभिः पूर्वाह्ने विप्रकीर्णा दिशि दिशि विरमत्यन्ये संहारभाजः दीप्तांशोर्दीर्घदुःखप्रभव भव भयोधन्वदुत्तारनावः गावो वः पावनानां परमपरिमितां प्रीतिमुत्पादयन्तु बन्धध्वंसैकहेतुं शिरसि नतिरसा बद्धसन्ध्याञ्जलीनां लोकानां ये प्रबोधं विदधति विपुलाम्भोजखण्डाञ्च एव ते युष्माकं स्वचित्तप्रथितपृदुतरा प्रार्थनाकल्पवृक्षाः कल्पन्तां निर्विकल्पं दिनकरकिरणाः केतवः कल्मषस्य।